ॐ श्रीकृष्णपरब्रह्मणे नमः ॐ शुक्लाम्भरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपसान्तये ॐ अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येना। तस्मै श्रीगुरवे नमः ॐ कृष्णं कमलपत्राक्षं पुण्यश्रवणकीर्तनं वासुदेवं जगद्योनिं नौमि नारायणं हरिं ॐ व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वैब्रह्मनिधये वासिष्ठाय नमो नमः ॐ नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् ॐ श्रीकृष्णपरब्रह्मणे नमः श्रीमद्भगवद्गीता द्वितीयोऽध्यायः सांख्ययोगः सञ्जयं वाचः तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं विशीदं तमिदं वाक्यं उवाच मधुसूदनः तं तथा कृपयाविष्टं अश्रुपूर्णाकुलेक्षणं विशीदं तमिदं वाक्यं उवाच मधुसूदनः श्रीभगवानुवाचः कुतस्त्वाकस्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुना क्लैव्यमास्म गमः पार्था नैतत्त्वय्युपपद्यते क्षुद्रं हृदयदौर्भल्यं त्यक् स्तोत्विष्टपरं तपा अर्जुनं वाचः कथं भीष्ममहं संख्ये द्रोणं च मधुसूदना इशुभिप्रतियोत्स्यामि पूजार्हाम् अरिसूदना गुरुनः त्वाहि महानुभावान् श्रेयो भोक्तुं वैक्ष्यमपीहलोके हत्वार्थकामांस्तु गुरूनिहैव भुंजीयभोगान्हृदिरप्रदिग्धान् न चैतद्विद्मकतरन्नो गरीयो यत्त्वा जयेमय दिवा नो जयेयुः यानेवह त्वान जिजीविषामा स्तेवावस्थिताः प्रमुखेतार्थराष्ट्राः कार्पण्यदोषोपहतस्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः यच्छ्रेयः सान्निश्चितं रोहितन्मे शिष्यस् तेऽहंसादि मां त्वां प्रसन्नम् न हि प्रपश्यामि ममापनुत्यात् यच्छोकमुच्चोषणमिन्द्रियाणाम् अपाव्यभूमा वसपत्नमृद्धं राज्यं सुराणामपि छाधिपत्यम् सञ्जयं वाचः एवमुक्त्वा हृषी केशं गुडाकेशः परन्तपः नयोत्स्य इति गोविन्द उक्त्वा तूष्णीं बभूवः तमुवाच हृषीकेशः प्रहसन्निवभारता सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः श्रीभगवानुवाचः अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे गतासु न गतासूंश्च नानुशोचन्ति पण्डिताः नत्वेवाहं जातुनासं। न त्वं नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परं देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिः धीरस्तत्र न मुह्यति मात्रास्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः आगमापायिनो नित्याः तां स्थितिक्षस्वभारता यं हि त्येते पुरुषं पुरुषर्षभा समदुःखसुखं धीरं सोमृत भायकल्पते नासतो विद्यते भावो नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तः त्वनयोस्त्वदर्शिभिः अविनाशितु तद्विद्धि येन सर्वमिदं ततम् विना समव्ययस्यास्य न कश्चित् कर्तुमर्हति अन्तवन्त इमे देहा नित्यस्योक्ता शरीरिणः अनासिनो प्रमेयस्य तस्माद्युद्धस्वभारता ययेन वेत्तिहन्तारम् यस्तैनम् मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयः अजो नित्यशाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वेदाविनाशिनं नित्यं ययेन मजमव्ययं कथं स पुरुषः पार्थः खं घातयति हन्तिकं वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरो तथा शरीराणि विहाय जीर्णा अन्यानि संयाति नवानि देही नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं त्यापो न शोषयति मारुतः अच्छेद्योयमदाह्योऽयम् अक्लेद्योऽसोष्य एव च नित्यः सर्वगतस्ताणुः अचलोऽयं सनातनः अव्यक्तोऽयमचिन्त्यो या अविकार्योऽयमुच्यते तस्मादेवं विदित्वैनम् ननुशोचितुमर्हसि अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्युः ध्रुवं जन्ममृतस्य च तस्मादपरिहार्यर्थे न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवना कश्चिदेनम् आश्चर्यवद्वदति तथैव चान्यः श्रुत्वाप्येनं श्रुत्वाप्येन वेदन चैव कश्चित् देही नित्यमवद्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्ममपि चावेक्ष्य नविकम्पितुमर्हसि धर्म्याद्युद्धाश्रेयोन्यत् क्षत्रियस्य न विद्यते यदृच्छयाचोपपन्नं स्वर्गद्वारमपावृतं सुखिनक्षत्रिया पार्थ लभन्ते युद्धमीदृशम् अत चेत्वमिमं धर्म्यं सङ्ग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययां सम्भावितस्य चाकीर्तिः मरणादतिरिच्यते भयाद्रणादुपथरं मन्यन्ते त्वां महारताः येषां च त्वं बहुमतो भूत्वा यास्य शिलाघवम् अवाच्यवादांश्च बहून् वदिष्यन्ति तवाहिताः निन्दं तस्तव सामर्थ्यं ततो दुःखतरं नु किं हतो वा प्राप्स्यसे स्वर्गं जित्वा वा भोक्ष्यसे महीं तस्मादुत्तिष्ठकौन्तेया धाय कृतनिश्चयः सुखदुःखे समीकृत्वा लाभालाभाजया जयौ ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि एशाते ते बिहता साङ्ख्ये भुत्तिर्योगेत्विमां शृणु भुत्यायुक् तोययापार्था कर्मबन्धं प्रहास्यसि नेहाविक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिः एकेह कुरुनन्दना बहुसा काह्यनन्ताश्च भूत्तयो व्यवसायिनां यामिमां पुष्पितां वाचं प्रवदं त्यविपश्चितः वेदवाधरथा पार्था नान्यदस्तीतिवादिनः कामात्मानः स्वर्गपराः जन्मकर्मफलप्रदां प्रियाविशेषबहुलां भोगैश्वर्यगतिं प्रति भोगैश्वर्यप्रसक्तानां तया प्रहृतचेतसां व्यवसायात्मिका बुद्धिः समाधौ न विधीयते त्रैगुण्यविषया वेदा निस्त्रैगुण्यो भवर्जुना निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान् यावानर्थबुदपाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येभाधिकारस्ते मा फलेषु कदाचना मा कर्मफलहेतुपोहा मा ते सङ्गोस्त्वकर्मणि योगस्तः कुरु कर्माणि सङ्गं त्यक् धनं जया सिद्ध्यसिद्ध्योः समो भूत्वा समत्वं योग उच्यते धूरेण ह्यवरं घर्म बुद्धियोगाधनं जया बुद्धौ शरणमन्विच्छा कृपणाः फलहेतवः बुद्धियुक्तो जहातीह उभे सुकृतदुष्कृते तस्माद्योगाय युच्यस्व योगः कर्मसु कौसलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ताः पदं गच्छन्त्यनामयम् यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति तदा गं तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुतिविप्रतिपन्ना ते यदा स्तास्यति निश्चला समाधावचला बुद्धिः तदा योगमवाप्स्यसि अर्जुनं वाचः स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशवा स्थितधीः किं प्रभाषेता किमासीतः प्रसीत किं श्रीभगवानुवाचः प्रजहाति कामान् सर्वान् पार्थमनोगतान् आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते दुःखेष्वनुद्विग्नमनाः सुखेषु विगतस्पृहः वीतरागभयक्रोधः स्थित यः सत्रा नभिस्नेहः नाभिनन्दति न तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते चायं सर्वसः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यततो ह्यपि कौन्तेया पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्तिप्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीतमत्परः वसे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो सङ्गात् संजायते कामः कामात् क्रोधोऽपि जायते क्रोधाद् भवति सम्मोहः संगोहा, सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशाद् बुद्धिनाशो बुद्धिनासात् प्रणश्यति रागत्वेषवियुक्तैस्तु विषयानिन्द्रियैश्चररन् आत्मवस्यैर्विधेयात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतस्सो ह्यासु बुद्धिपर्यवतिष्ठति नास्ति बुद्धिरयुक् तस्या न चायुक्तस्य भावना न चाभावयतः शान्तिः अशान्तस्य कुतः सुखम् इन्द्रियाणां हि चरतां यन्मनोनु तदस्य हरति प्रज्ञां वायुर्नावमिभाम्भसि तस्माद्यस्य महाबाहो निगृहीतानि सर्वसः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता यानि सा सर्वभूतानां तस्यां जागर्ति जागर्तिसंयमी यस्यां जागृतिभूतानि सा नि सा पश्यतो मुनेः आपूर्वमाणमचलप्रतिष्ठं समुद्रमापः प्रविशन्ति यद्वत् तद्वत् कामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी विहाय कामान् यस्वरान् पुमांश्चरति नि स्पृह निर्ममो निरहङ्कारः सशान्तिमधिगच्छति एषा ब्राह्मीस्थितिः पार्था नैनां प्राप्य विमुह्यति स्थित्वास्यामं तकालेऽपि ब्रह्म ओम् तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे साङ्ख्ययोगो नाम द्वितीयोऽध्यायः सर्वं श्रीकृष्णार्पणमस्तु